अस्य श्रीभगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, सूर्यनारायणो देवता, सूं बीजं, यं शक्तिः, मं कीलकं, मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अरुणाय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठिकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां।